मत्स्यपुराणम् एकोनविंशोऽध्यायः। श्राद्धकल्पे फलानुगमनकथनम्। ऋषय ऊचुः कथं कव्यानि देयानि हव्यानि च जनैरिह गच्छन्ति पितृलोकस्तान् प्रापकः कोऽत्र गद्यते। यदि मर्त्यो द्विजो भुङ्क्ते हूयते यदि वानले शुभाशुभात्मकै प्रेतैर्दत्तं तद्भुज्यते कथम्। सूत उवाच वसून् वदन्ति च पितॄन् रुद्रांश्चैव पितामहान् प्रपितामहांस्तथादित्यान् इत्येवं वैदिकी श्रुतिः। नाम गोत्रं पितॄणां तु प्रापकं हव्ये कव्ययोः श्राद्धस्य मन्त्र श्रद्धा च उपयोज्यते भक्तितः। अग्निष्वात्तादयस्तेषाम् आधिपत्ये व्यवस्थिताः नाम गोत्रकालदेशा भवान्तरगतानपि प्राणिन प्रीणयन्त्येते तदाहारत्वमागतान्। देवो यदि पितजातः शुभः कर्माणुयोगतः तस्यान्नमृतं भूत्वा दिव्यत्वेऽप्यनुगच्छति दैत्यत्वे भोगरूपेण पशुत्वे च तृणं भवेत्। श्राद्धान्नं वायुरूपेण सर्पत्वेऽप्युपतिष्ठते पानं भवति यक्षत्वे राक्षसत्वे तथामिषम् धनुजत्वे तथा माया प्रेतत्वे रुधिरोदकम् मनुष्यत्वेन्नपानानि नानाभोगरसं भवेत्। रतिशक्ति स्त्रियकान्ता भोज्यं भोजनशक्तिता दानशक्ति सविभवा रूपमारोग्यमेव च। श्रद्धा पुष्पमिदं प्रोक्तं फलं ब्रह्म समागमः आयो पुत्रान् धनं विद्यां स्वर्गं मोक्षं सुखानि च राज्यं चैव प्रयच्छन्ते प्रीतपितृगणान्। श्रूयते च पुरा मोक्षं प्राप्ता कौशिकसूनवः पञ्चभैर्जन्म सम्बन्धैर्गता विष्णो परं पदम् पञ्चभैर्जन्म सम्बन्धैर्गता विष्णो परं पदम्। इति श्रीमत्स्ये महापुराणे श्राद्धकल्पे फलानुगमनं नामैकोनविंशोऽध्यायः।